मम नाम साई समृद्धि अहम् इदानीं गुरु अष्टकम् स्तोत्रं वदामि शरीरं सुरूपं तथा वाकलद्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन लग्नं गुरोरङ्घ्रि पद्मे ततर्किं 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 कलत्रं धनं पुत्र पौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं मनश्चेन लग्नं गुरोरङ्घ्रि पद्मे ततर्किं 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 षडङ्गादि वेदो मुखे शास्त्रविद्या कवित्वादि गद्यं सुपद्यं करोति मनश्चेन लग्नं गुरोरङ्घ्रि पद्मे ततर्किं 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 विदेशेषु मन्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्चेन लग्नं गुरोरङ्घ्रि पद्मे ततर्किं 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 क्षमामण्डले धूपभूपालवृन्दैः सदा सेवितं यस्य पादारविन्दं मनश्चेन लग्नं गुरोरङ्घ्रि पद्मे ततर्किं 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 यशो मे गतं दिक्षु दानप्रतापाश्चगत्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन लग्नं गुरोरङ्घ्रि पद्मे ततर्किं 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 न भोगेन योगेन वा वाजिराजं न कान्तामुखेनैव वित्तेषु चित्तं मनश्चेन लग्नं गुरोरङ्घ्रि पद्मे ततर्किं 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 अरण्येन वा स्वस्य गेयेन कार्ये न देहे मनोवर्तते मे त्वनर्घ्ये मनश्चेन लग्नं गुरोरङ्घ्रि पद्मे ततर्किं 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 गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी जगेति लभेद्वाञ्छितार्थ पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम्।